ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकि रामायणं किष्किन्धाकाण्डं एकादश सर्गः। बालिबलाविष्करणं। रामस्य वचनं श्रुत्वा हर्षपौरुषवर्धनं सुग्रीवपूजयाञ्चक्रे राघवं प्रशंस च असंशयं प्रज्वलितैः तीक्ष्णैर्मर्मातिकैशरैः त्वं दहे कुपितो लोकान् युगान्त इव भास्करः। बालिनः पौरुषं यत्तद् यच्च वीर्यं धृदिच्छयां तत्ममैकमनाश्रित्वा विधस्त्वयदनन्तरं समुद्रात् पश्चिमात् पूर्वं दक्षिणादपि चोत्तरं क्रामद्यनुदिते सूर्ये बाली व्यपगदक्लमः। अग्राण्यारुह्य शैलानां शिखराणि महान्त्यपि ऊर्ध्वम् उत्पात्य तरसा प्रतिगृह्णाति वीर्यवान्। बहवः सारवन्तश्च वनेषु विविधा द्रुमाः बालिना तरसा भग्नाः बलं प्रतयतात्मनः। महिषो दुन्दुभिर्नाम कैलासशिखरप्रभः बलं नागसहस्रस्य धारयामास वीर्यवान्। वीर्योऽसेकेन दुष्टात्मा वरदानाच्च मोहितः जगाम सुमहाकायः समुद्रं सरितां पदिम् ऊर्मिमन्तमभिक्रम्य सागरं रत्नसञ्चयं मह्यं युद्धं प्रयच्छेति तमुवाच महार्णवम्। ततः समुद्रो धर्मात्मा समुत्थाय महाबलः अब्रवीद् वचनं राजन् असुरं कालचोदितं समर्थो नास्मि ते दातुं युद्धं युद्धविशारद। श्रूयतामभिधास्यामि यस्ते युद्धं प्रदास्यति शैलराजो महारण्ये तपस्वि शरणं परं शङ्करश्वशुरो नाम्ना हिमवानिति विश्रुतः। महाप्रस्रवणोपेदः बहुकन्धरनिर्धरः स समर्थस्तव प्रीतिम् अतुलां कर्तुमाहवे। तं बीदयिति विज्ञाय समुद्रम् असुरोत्तमः हिमवद्वनमागच्छत् चरश्चापादिवच्युतः। ततस्तस्य गिरे श्वेता गजेन्द्रविपुला शिलाः शिक्षेप बहुधा भूमौ दुन्दुभिर्विननाथ च। ततः श्वेताम्बुदाकारः सौम्यप्रीतिकराकृतिः हिमवान् अब्रवीत् वाक्यं स्व एव शिखरे स्थितः। क्लेष्टुमर्हसि मां न त्वं दुन्दुभे धर्मवत्सल रणकर्मस्वकुशलः तपस्वि शरणं ह्यहं। तस्य तद्वचनं श्रुत्वा गिरिराजस्य धीमतः उवाच दुन्दुभिर्वाक्यं रोक्षात् संरक्तलोचनः। यदि युद्धे समर्थस्त्वं मद्भयाद्वा निरुद्यमः तमाक्षस्व प्रदत्यान्मे योध्ययुद्धं युयुत्सतः। हिमवान् अब्रवीद् वाक्यं श्रुत्वा वाक्यविशारदः अनुक्तपूर्वं धर्मात्मा क्रोधात्तम् असुरोत्तमं। बाली नाम महाप्राज्ञः चक्रतुल्यपराक्रमः अद्यास्ते वानरः श्रीमान् किष्किन्धामतुलप्रभां ससमर्थो महाप्राज्ञः तव युद्धविशारदः द्वन्द्वयुद्धं महद्दातुं न मुचेरिव वासवः। तं शीघ्रमभिगच्छत्वं यदि युद्धमिहेच्छसि स हि दुर्दर्शनो नित्यं शूरः समरकर्मणि। श्रुत्वा हिमवतो वाक्यं क्रोधाविष्टः स दुन्दुभिः जगाम तां पुरीं तस्य किष्किन्धां वालिनस्तदा धारयन्माहिषं रूपं धिष्णशृङ्गो भयावहः प्रावृषीव महामेघः तोयपूर्णो नभस्थले। ततस्तद्वारमागम्य किष्किन्धायां महाबलः ननर्द कम्पयन् भूमिं दुन्दुभिर्यतां
समीपस्तान् द्रुमान् पञ्जन् वसुधां धारयन् कुरैः विषाणे नोल्लिकन् दर्भात् तद्वारं द्विरतो यताम् अन्तःपुरगतो वाली श्रुत्वा शब्दममर्षणः निष्पपादसहस्रीभिः ताराभिरिव चन्द्रमाः मिदं व्यक्ताक्षरपदं तमुवाचाददुन्दुभिं हरीणामीश्वरो वाली सर्वेषां वनचारिणां किमर्थं नगरद्वारम् इदं रुद्वा विनर्दसि दुन्दुभे विदितो मेसि रक्षप्रणान् महाबल तस्य तद्वचनं श्रुत्वा वानरेन्द्रस्य धीमतः उवाच दुन्दुभिर्वाक्यं रोषात् संरक्तलोचनः न त्वं स्त्रीसन्निधौ वीर वचनं वक्तुमर्हसि मम युद्धं प्रयच्छाद्य ततो ज्ञास्यसि ते बलम् अथवा धारयिष्यामि क्रोधमद्य निशामिमां गृह्यतामुदयस्वैरं कामभोगेषु वानर दीयतां सम्प्रदानं च परिष्वज्य च वानरान् सर्वशाखामृगेन्द्रस्त्वं संसादय सुहृज्जनं सुदृष्टां कुरु किष्किन्धां कुरुष्वात्मसमं पुरे क्रीडस्व च सहस्रीभिः अहं ते दर्भनाशनः योगिमत्तं प्रमत्तं वा सुप्तं वा रहितं वृषं हन्याक्सभ्रूणः लोके त्वद्विधं मदमोहितं सप्रहस्याब्रवीन्मन्दं क्रोधात्तमसुरोत्तमं विसृज्यता स्त्रियः सर्वाः तारा प्रभृतिकास्ततां मत्तोऽयमिति मामंस्ताः यद्यपि संयुगे मदोऽयं सम्प्रहारेऽस्मिन् धीरपानं समर्थ्यतां तमेव मुक्त्वा संक्रुद्धः मालां उक्षिप्य काञ्चनीं पित्रा दत्तां महेन्द्रेण युद्धाय व्यवतिष्ठत विषाणयोर्गृहीत्वा तं दुन्दुभिं गिरिसन्निभम् अविद्यकतता वाली विनदन् कविकुञ्जरः वाली व्यापादयाञ्चक्रे ननर्त च महास्वनं श्रोद्राभ्यामदरक्तं तु तस्य शुस्रावपात्यतः तयोस्तु क्रोधसंरम्भान् परस्परजयैषिणोः युद्धं समभवेत् घोरं दुन्दुभिर्वानरस्य च अयुध्यत तदा वाली शक्रतुल्यपराक्रमः मुष्टिभिर्जानुभिः पद्भिः शिलाभिः पादपैस्तथा परस्परं ज्ञदोस्तत्र वानरासुरयोस्तदा आसीदीनोऽसुरो युद्धे शक्रशूनुर्व्यवर्धत तं तु दुन्दुभिमुद्यम्य धरण्यामभ्यपादयन् युद्धे प्राणहरे तस्मिन् निष्पिष्टो दुन्दुभिस्तथा पपाद च महाकायः क्षितौ पञ्चत्वमागतः तं तोलयित्वा बाहुभ्यां गदसत्वमचेतनं शिक्षेप बलवान् वाली वेगेनैकेन योजनं तस्य वेगप्रविद्धस्य वक्त्राक्षदज बिन्दवः प्रपेतुर्मारुतो क्षिप्ताः मतङ्गस्याश्रमं प्रति तान् दृष्ट्वा पतितांस्तस्य मुनिशोणितविपृशः क्रुद्धस्तस्य महाभागः चिन्तयामास गोन्वयं येनाहं सहसा स्पृष्टः शोणितेन दुरात्मना कोऽयं दुरात्मा दुर्बुद्धिः अकृतात्मा च बालिशः इत्युक्त्वाद विनिष्क्रम्य ददर्श मुनिपुङ्गवः महिषं पर्वताकारं गदासुं पतितं भुवि स तु विज्ञाय तपसा वानरेण कृतं हितत् उक्ससर्ज महाशापं क्षेप्तारं वालिनं प्रति इह तेना प्रवेष्टव्यं प्रविष्टस्य वधो भवेन् वनं मत्संश्रयं येन दूषितं रुधिरस्रवैः संभग्ना पातपाच्छे मे क्षिपतेहासुरीं तनुं
समन्दात् योजनं पूर्णम् आश्रमं मामकं यदि आगमिष्यति दुर्बुद्धिः व्यक्तं स न भविष्यति ये चाभिसच्छिवास्तस्य संश्रिता मामकं वनं न च तैरिकवस्तव्यं श्रुत्वा यान्तु यथा सुखं यदि तेऽपि तिष्ठन्ति शभिष्येतानपि ध्रुवं वनेऽस्मिन् मामकेत्यर्थं पुत्रवत् परिपालिते पत्राङ्कुरविनाशाय फलमूलाभवाय च दिवसश्चास्य मर्यादा यं द्रष्टाश्वोऽस्मि वानरं बहुवर्षसहस्राणि स वै शैलो भविष्यति तदस्ते वानरा श्रुत्वा गिरं मुनिसमीरिता निश्चक्रमुर्वणात् तस्मात् तान् दृष्ट्वा वालिरब्रवीत् किं भवन्तः समस्ताश्च मदङ्गवनवासिनः मत्समीपमनुप्राप्ता अपि स्वस्ति वनौकसां ततस्ते कारणं सर्वं तदा शापं च वालिनः सशंसुर्वानरा सर्वे वालिने हेममालिने एतच्छ्रुत्वा तदा वाली वचनं वानरेरितं स महर्षिं तमासाद्य याचते स्म कृताञ्जलिः महर्षिस्तमनादृत्य प्रविवेशाश्रमं तदा शापधारणभीतस्तु वाली विह्वलतां गतः ततः शापभयाद्भीतः ऋष्यमूकं महागिरिं प्रवेष्टुं नेच्छति हरिः द्रष्टुं वापि नरेश्वर तस्या प्रवेशं ज्ञात्वाहम् इदं राममहावनं विचरामि सहामाद्यः विषादेन विवर्जितः एषोऽस्ति निचयस्तस्य दुन्दुभे सम्प्रकाशते वीर्योत्सेकान्निरस्तस्य गिरिकूटोपमो महान् इमे च विपुलाशालाः सप्तशाखावलम्बिनः यत्रैकं घटते वाली निष्पत्रयितुमोजसा एतदस्या समं वीर्यं मया राम प्रकीर्तितं कथं तं वालिनं हन्तुं समरे शक्ष्यसे नृप तथा ब्रुवाणं सुग्रीवं प्रहसन् लक्ष्मणो ब्रवीन् कस्मिन् कर्मणि निर्वृत्ते श्रद्धज्ञा वालिनो वदं तमुवाचाद सुग्रीवः सप्तसालानि मान् पुराम् एवमेकैकशो वाली विव्यादादशचासकृत् रामो विदारये देशां बाणेनैकेन चेद्रुमं वालिनं निहतं मन्ये दृष्ट्वा रामस्य विक्रमं हतस्य महिषस्यास्ति पादेनैकेन लक्ष्मण उद्यम्याद प्रक्षिप्ये चेत् तरसा द्वे धनुष्यते एवमुक्त्वा तु सुग्रीवः रामं रक्तान्तलोचनं ध्यात्वा मुहूर्तं काकुस्तं पुनरेव वचो ब्रवीत् शूरश्च शूरकादी च प्रख्यातबलपौरुषः बलवान् वानरो वाली संयुगेष्वपराजितः दृश्यन्ते चास्य कर्माणि दुष्कराणि सुरैरपि यानि सञ्चिन्त्य भीतोऽहं ऋष्यमूकं समाश्रितः तमजय्यमदृश्यं च वानरेन्द्रममर्षणं विचिन्तयन्न मुञ्चामि ऋष्यमूकमहं द्विमम् उद्विग्नशङ्कितच्चापि विचरामि महावने अनुरक्तैः सहामात्यैः हनुमत्प्रमुखैर्वरैः उपलब्धं च मे श्लाघ्यं सन्मित्रं मित्रवत्सल त्वामहं पुरुषं व्याघ्र हिमवन्तमिवाश्रितः किं तु तस्य बलज्ञोऽहं दुर्बलशालिनः अप्रत्यक्षं तु मे वीर्यं समरे तव राघव न कल्वकं त्वां तुलये नावमन्ये न भीषये कर्मपिस्तस्य भीमैस्तु कातर्यं जनितं मम कामं राघवते वाणी प्रमाणं धैर्यमाकृतिः सूचयन्ति परं तेजः पस्मच्छन्नमिवानलं तस्य तद्वचनं श्रुत्वा सुग्रीवस्य महात्मनः स्मितपूर्वमतो रामः प्रत्युवाच हरिं प्रभुः यदि न
प्रत्ययोऽस्मासु विक्रमे तव वानर प्रत्ययं समरे श्लाघ्यम् अहमुत्पादयामि ते एवमुक्त्वा तु सुग्रीवं सान्त्वं लक्ष्मणपूर्वजः राघवो दुन्दुभे कायं पादाङ्गुष्ठेन लीलया तोलयित्वा महाबाहुः चिक्षेप दशयोजनम् असुरस्य तनुं शुष्कां पादाङ्गुष्ठेन वीर्यवान् क्षिप्त्रं दृष्ट्वा ततः कायं सुग्रीवः पुनरब्रवीत् लक्ष्मणस्याग्रतो रामं तपन्तमिव भास्करं हरीणामग्रतो वीरम् इदं वचनमर्थवत् आर्द्रसमांसप्रत्यग्रह क्षिप्तकायः पुरासके लघु सम्प्रति निर्मांसः तृणभूदच्च राघव परिश्रान्तेन मत्तेन भ्रात्रा मे वालिना तदा क्षिप्तमेवं प्रहर्षेण भवता रघुनन्दन नात्र शक्यं बलं ज्ञातुं तव वा तस्य वादिगम् आर्द्रं शुष्कमिति ह्येतत् सुमहद्राघवान्तरं स एव संशयस्ताद तव तस्य च यद्बले सालमेकं तु निर्भिन्द्याः भवेद्व्यक्तिर्बलाबले कृत्वेदं कार्मुकं सज्जं हस्तिहस्तमिवाततम् आकर्णपूर्णमायम्य विसृजस्व महाशरम् इमं हि सालं प्रहितस्त्वया शरः न संशयोऽत्रास्ति विदारयिष्यति अलं विमर्शेण मम प्रियं ध्रुवं कुरुष्व राजात्मज शापितो मया यथा हि तेजस्सुवरः सदा रविः यथा हि शैलो हिमवान् महादृशो यथा चतुष्पाक्सु च केसरी वरः तथा नराणामसि विक्रमे वरः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे वालिबलाविष्करणं नाम 11 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।